नमस्ते प्रिय प्रेक्षकाः। अत्र त्रिग्रहयोगमधिकृत्य चर्चामेव वयं करोमि। अत्र त्रिग्रहयोगे अधुना वयं सूर्यचन्द्रशुक्राणां त्रिग्रहाणां योगः कथं भविष्यतीति चर्चामेव कुर्मः। आदौ अहम् एतदधिकृत्य श्लोकः पठामि। परधनहरणे निपुणः परदानरतश्च शास्त्रनिपुणश्च रविचन्द्रदैत्यपूज्यैः एकस्थैः जायते मनुजः। एकस्थैः रविचन्द्रदैत्यपूज्यैः अत्र रविचन्द्रशुक्राणां योगे जातः नरः कीदृशः भवति? सः परधनहरणे निपुणः भवति। पराणाम् अथवा परस्य धनम् अपहर्तुं सः समर्थः भवति इत्यर्थः। अन्येषां धनं कीदृशरीत्या अपहर्तुं शक्यते इत्यस्मिन् विषये सः अग्रगण्यः भवति इत्यर्थः। सः परदाररथश्च भवति। सः अन्यस्त्रीणां रथः आसक्तः भवति। अन्यस्य स्त्रीणां विषये तस्य आसक्तिरस्ति इत्यर्थः। सः शास्त्रनिपुणः भवति। सः शास्त्रसम्बन्धिनि विषयेषु सः निपुणः भवति। तस्य विशेषज्ञानमस्ति इति अत्र कल्याणवर्मा समर्थयति त्रिग्रहयोगेऽस्मिन्। ईदृशः नरः एव अस्मिन् त्रिग्रहयोगे जनयति इति अर्थः। धन्यवादः।